या निशा सर्वभूतानां तस्यां जागर्ति संयमी, यस्यां जाग्रति भूतानि सा निशा पश्यतो मुनेः। या निशा सर्वभूतानां, या निशा सर्वभूतानां तस्यां जागर्ति संयमी, तस्यां जागर्ति संयमी, यस्यां जाग्रति भूतानि, यस्यां जाग्रति भूतानि सा निशा पश्यतो मुनेः, सा निशा पश्यतो मुनेः। या निशा सर्वभूतानां तस्यां जागर्ति संयमी, यस्यां जाग्रति भूतानि सा निशा पश्यतो मुनेः।